हरि ओम्। नमः सर्वेभ्यः। भवतां सर्वेषाम् अपि श्रीमद्भगवद्गीतायाः अस्य वर्गस्य द्वितीये दिने भवतां स्वागतम्। अग्रे वयं श्रीमद्भगवद्गीतायाः स्थूलस्वरूपम् एकवारं पश्यामः। अत्र 18 अध्यायाः सन्ति इति वयं जानीमः। तत्र अध्यायाः इमे भवन्ति। अत्र वस्तुतः यदा व्यासेन भगवद्गीता विरचिता तदानीम् अध्यायशः विभागः व्यासेन कृतः वर्तते, परन्तु अध्यायनाम तु अग्रे आगतैः आचार्यैः तानि नामानि उपस्थापितानि। कथं नाम तत्र तस्मिन् अध्याये यः विषयः प्रमुखतया चर्चितः वर्तते तदनुगुणं तत्र यः मुख्यविषयः अस्ति तदनुगुणं तत्र अध्यायस्य नाम अन्यैः आचार्यैः तन्नाम दत्तं वर्तते। यथा अर्जुनविषादयोगः इत्युक्ते तस्मिन् अध्याये मुख्यः विषयः अर्जुनस्य विषादः एव। कथं अर्जुनस्य विषादः जायते, तेन अर्जुनस्य प्रवृत्तिः कथं भवति, एतत् सर्वं तस्मिन् अध्याये भवति इति कारणेन तत्र मुख्यः विषयः अर्जुनविषादः इति कारणेन अध्यायस्य नाम अर्जुनविषादयोगः इति अध्यायस्य नाम। एवम् 18 अध्यायानामपि तन्मुख्यविषयम् आधारीकृत्य तत्र नामानि दत्तानि। यथा अर्जुनविषादयोगः, साङ्ख्ययोगः, कर्मयोगः, ज्ञानकर्मसन्न्यासयोगः, सन्न्यासयोगः इत्येवं नामानि भवन्ति। पुनः तत्र प्रत्येकम् अध्याये अपि कति श्लोकाः भवन्ति इत्यपि अत्र दृश्यते, परन्तु अस्माभिः अस्मिन् वर्गे प्रथमयोः द्वयोः अध्याययोः एव अध्ययनं भवति। पुनः अग्रे पठिष्यामः। अत्र अध्यायस्य नाम इदानीम् अन्यत्र प्रायशः अध्यायः इति शब्दप्रयोगः भवति, एवं भिन्नभिन्नशब्दाः भवन्ति, अध्यायपर्यायशब्दाः। अत्र भगवद्गीतायां योगः इति शब्दः प्रयुज्यते। अत्र योगशब्दस्य अनेक अर्थाः भवन्ति। तत्र एकः अर्थः अध्यायः इति अर्थः तस्य भवति। अत्र अर्जुनविषादयोगः नाम अर्जुनविषाद अध्यायः इति अर्थः। अतः सर्वत्र योगः इति उच्यते। अतः योगः इत्यनेन तत्र अन्यथा न चिन्तनीयं, योगः नाम अध्यायः इत्येव चिन्तनीयं तत्र। अनन्तरम् अत्र मुख्यः अन्यः कश्चन विषयः। अत्र प्रथम अध्यायः विशिष्टः अध्यायः, तथा द्वितीय अध्यायः तथा अन्तिमः अध्यायः अपि विशिष्टः अध्यायः। अत्र प्रथम अध्यायः सर्वदा पूर्वपीठिका एव भवति भगवद्गीतायाः। साहत्य 47 श्लोकाः सन्ति तत्र वस्तुतः सम्पूर्ण भगवद्गीतायाः पूर्वपीठिका भवति। सो तत्र किमर्थम् अत्र गीताशास्त्रस्य आवश्यकता का अस्ति तद् ज्ञातुं तत्र प्रथम अध्यायस्य सम्यक् अध्ययनं भवति चेत् तर्हि तत्र भगवद्गीतायाः आवश्यकता का अस्ति इति ज्ञायते अग्रे। So it's basically the first chapter is the problem statement and remaining all chapters are the solution for that. So the more we understand the first chapter, the problem correctly, so we will be able to relate the solution or we can apply the solution correctly to it. So that's how the entire chapter. So that's why the प्रथमाध्यायः तत्र विशिष्टः भवति। तत्र समस्यायाः का समस्या तत्र सम्यक् विव्रियते। अत्र अयं विषयः द्वितीय अध्याये अपि क्वचित् भवति। तत्र 10 श्लोकाः यावत् तत्र अयं विषयः भवति। सो 47 + 10, सो टोटल् 57 श्लोकाः पूर्वपीठिकारूपेण भवन्ति। So these 57 shlokas, they discuss only about the problem statement, and the remaining shlokas they talk about that after
10th shloka in the second chapter, that is from 11th shloka onwards. तत्र actual Bhagavad Gita उपदेशः आरभ्यते. So ततः आरभ्य 18 अध्यायपर्यन्तं स उपदेशः प्रचलति. अतः अत्र भगवद्गीतायाः मुख्यः विषयः द्वितीयाध्याये 11 श्लोके एव भवति. अतः सः श्लोकः उपक्रमश्लोकः इति उच्यते. So that shloka is actually called as Upakrama shloka, because that is where the actual the tattvam of Bhagavad Gita starts. तथैव सः उपदेशः आन्तं गच्छति. अन्ते 18 प्रायशः 66तमश्लोकपर्यन्तं सः उपदेशः भवति. So approximately around 66th shloka of 18th chapter. So तावत् पर्यन्तम् उपदेशः एव भवति. परन्तु मध्ये मध्ये संवादः, अर्जुनस्य प्रश्नः भवति, पुनः कृष्णस्य उत्तरं भवति, परन्तु मुख्यः विषयः तत्र उपदेशः एव. अतः तत्र अन्तिमः श्लोकः यः अस्ति सः श्लोकः उपसंहारश्लोकः इति उच्यते. So उपक्रमश्लोकः तस्मात् आरभ्य उपसंहारश्लोकपर्यन्तं भगवद्गीतायाः उपदेशः भवति. अत्र उपक्रमश्लोके असोच्यानन्वसोचस्त्वम् इत्येवम् आरभते. अन्तिमश्लोकः कथं तस्य समाप्तिः भवति, सर्वधर्मान् परित्यज्य इत्येवम् उक्त्वा अन्ते मा शुचः इति समाप्यते. तत्र विशेषः अयमेव उच्यते बहुधा. आरम्भः अपि असोच्यान् इति शोकविषय आरम्भः एव भवति. मा शुचः इति विषयः एव तत्र अन्ते अपि भवति. So if you join these two shlokas, that's the entire sara of Bhagavad Gita in a way. So asocya anvasochastvam. So you are thinking something about, you are worrying about something which are not to be worried about. That's what the shloka starts. And at the end, sarva dharma paritijya mamekam vraja anantram tatra ma suchaha. So don't worry. So you're worrying about the things that are not meant for worrying. So don't worry. That's the entire Bhagavad Gitayaha saraha. And how that is achieved, that is what is discussed in detail in all other adhyayas. Prathama. अत्र द्वितीयः विषयः, अत्र द्वितीय अध्यायस्य विशेषः कश्चन वर्तते. अत्र द्वितीय अध्याये भगवद्गीतायाः सारः तत्र वर्तते. So entire Bhagavad Gita sara you can see in the second chapter. So probably if you are able to understand the second chapter, it means that you understood most of the Bhagavad Gita. So that's how it is taken. यतः तत्र आत्मविचारः अपि भवति, कर्मयोगः अपि भवति, धर्माधर्मविचारः अपि भवति, पुनः स्थितप्रज्ञस्य लक्षणमपि तत्र भवति. सर्वं यत्किमपि भगवद्गीताद्वारा अस्माभिः ज्ञातव्यं भवति तत्सर्वं तत्र बोधितमस्ति. So that's why if you see that chapter is little longer, it is 72 shlokas. तथैव अन्तिमम् अध्यायं पश्यामः चेत् तत्र अपि सः एव विषयः वस्तुतः विद्यते. So it's again a summary of entire Bhagavad Gita. So basically the first chapter is the Purva Pitaka problem statement, and the second chapter, that's the first chapter of the Upadesha, and the last chapter of Upadesha, that is 18th chapter. These two chapters are the summary of Bhagavad Gita, and the entire Upadesha is packed between these two chapters. So that is the overall Sthula Swarupam Bhavati Asyaha Bhagavad Gitayaha. Astu idanim agre kichit gachamah चेत् यद्यपि अत्र 18 अध्यायाः सन्ति, अध्यायाः त्रिधा विभक्ताः सन्ति. So it's all all those 18 adhyayas are split into 3 sections. So that is how I have also categorized here. So 6 chapters, they are grouped together and they kept in one group. And एतादृश व्यवस्था अत्र षट्कत्रयं नाम्ना ज्ञायते. अत्र त्रयाणां षट्कानां समाहारः षट्कत्रयं. षट्कं नाम
षडवयवाः सन्ति अस्य इति षट्कम् इति विवरणं तत्र. So there are 6 sections in the 6 sections or 6 chapters called as Shatkam. So like that there are 3 Shatkams, so it's called Shatkatrayam. किमर्थम् एतादृशविभागः क्रियते चेत् तत्र चर्चितः विषयः इट्स् आल्मोस्ट् तुल्यः दृश्यते इति कारणेन तत्र एतादृशविभागः कृतः वर्तते. एकवारं विषयं पश्यामः चेत् प्रथमषट्के अत्र जीवात्मस्वरूपम् इति उच्यते. जीवः कः इति तस्य स्वरूपं तत्र विव्रियते. पुनः तत्र मुख्यः विषयः कर्मयोगः भवति. जीवेन जीवस्वरूपं पुनः जीवेन कर्म कथं करणीयम् इत्येतत् तत्र विचार्यते. पुनः तत्र मुख्यः विषयः स्वप्रयत्नः इति उच्यते. The self effort is something discussed in detail, and the karma yoga and the jiva swarupa. That's a vishya for the first 6 chapters. And agrima षड् अध्यायेषु ईश्वर स्वरूपः भवति. So what is ईश्वर and how ईश्वरस्य तत्त्वं किं तत् सर्वं तत्र द्वितीये षट्के भवति. तत्र मुख्यः विषयः पुनः भक्तियोगः भवति. So all 6 chapters they deal with bhakti. And अत्र पुनः विषयः देवानुग्रहः एव विषयः भवति. So how the देवानुग्रह works and what is it and how it helps us. पुनः तृतीयषट्के जीवेश्वरैक्यम् इति विषयः. तत्र जीव ईश्वर अनयोः ऐक्यं कथं भवति इति विषयः तत्र दृश्यते. पुनः तत्र विषयः ज्ञानयोगः इति विषयः. So how with Jnana Yoga the Jiva Ishvara Aikyam happens, it's discussed in that section. Punah tatra Gunadharmaः अपि विचार्यन्ते. So like all the Gunatraya Vivechanam, like Sattva, Rajas, Tamas, and Deva Gunaha, Asura Gunaha, so all these things are actually discussed here. So Gunadharmaः अत्र मुख्यः विषयः. पुनः ज्ञानयोगः कथं करणीयः अत्र मुख्यः विषयः. जीवस्य ईश्वरस्य अनयोः ऐक्यता इति उच्यते. So this is how the entire Bhagavad Gita is categorized as Shatkatrayam, and these are the topics that we are going to discuss. But in our initial session we are going to take only 2 chapters, and in a way the first chapter is a problem statement that must be understood well, and the second chapter is the Sara of entire Bhagavad Gita, and it gives a very good starting point. If you are able to understand first 2 chapters thoroughly, probably the same thing will be elaborately discussed in the other adhyayas. We just have started the journey, so it will take some more time to reach our Dharmakshetra. So we'll need 1 or 2 more weeks to actually visit Dharmakshetra Shloka. So thank you all for watching this video online. If you like this, please like and share this video with others. So if you are interested to join this live session, please you can register for the course and you can join the live sessions, and ensure that you meet the prerequisites of this course. So hope this video is helpful, and thank you all. Let us meet in the next session. Dhanyavadaha.